विद्यां च यस्तद् वेदो भयं सः अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते। ईशावास्योपनिषदः वचनमिदं हृदि सन्धार्य विद्योपार्जनपराः संस्कृतज्ञानामृतपानिच्छुकाः सम्मान्यदर्शकाः प्रणमामि एषोऽहं मुकुलः। अहं ऋचापि संस्कृतामृतपानिच्छुकान् सर्वान् प्रियदर्शकान् सादरं नौमि। मुकुल, संस्कृत संवर्धनाय अत्र श्लोके निहित सुवचनानां स्वजीवने अनुपालनमस्ति अत्यावश्यकम्। सर्वथा सत्यमिदं वार्तावल्याः सुभाषितमाध्यमेन प्रयतामहे वयं यत् संस्कृतज्ञानार्णवात् निस्सार्य सुवचनमेकं प्रतिसप्ताहं स्वजीवने सन्धारयामः इति। तर्हि तादृशमेव वचनमेकं सार्थं जीवने सर्वथा व्यवहर्तुमपि सन्धारयामः, पुनरपि सुभाषितमाध्यमेनैव। निस्सारस्य पदार्थस्य प्रायेणाडम्बरो महान् न हि स्वर्णे ध्वनिस्तादृक् यादृक्कांसे प्रजायते। प्राय सारहीन वस्तुओं का दिखावा बहुत अधिक होता है। उदाहरणार्थ, स्वर्ण में इतनी ध्वनि नहीं होती जितनी पीतल में होती है। Often the most immaterial things make the loudest sound, just as a bronze article makes much noise than gold. मनस्यन्यद् वचस्यन्यद् कर्मण्यन्यद् दुरात्मनां मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम्। नानाविध वार्ता संकलन कर्म तत्परेषु वार्ताहरेष्वपि गुणोऽयं सर्वथा समायायात् इत्यभिलक्ष्य प्रियदर्शकाः, प्रस्तुमो वयं विश्ववर्तिनीः नानाविधाः वार्ताः प्रवाहि वार्ता माध्यमेन। अधिभारतं कोविड-19 इत्येतत् संक्रामकरोगपराणां प्रकरणानां संख्यायाम् अनारतम् आयाति न्यूनता। एतत् रोगविरुद्धं पुनः स्वास्थ्यम् अवाप्तवतां प्रातिशत्यमपि अजस्रं न्यूनायते। सर्वेषु राज्येषु सतीव्रं प्रचलति सूच्यौषधप्रयोगाभियानम्। तावत् केन्द्रीय स्वास्थ्य मन्त्रालयेन स्पष्टीकृतमिदं यत् न हि बहिर्वर्ति संस्थाभिः सह कोविन् इत्यत्रत्याः सूचनाः सम्प्रकाश्यन्ते। केन्द्र प्रशासनेन बालान् आलक्ष्य कोविड-19 इत्येतत् संक्रामकरोगविरुद्धं विज्ञापितमस्ति परामर्शप्रपत्रम्। अत्र रेमडेसिविर इत्यस्य औषधस्य अथ 5 वर्षाभ्यन्तर वयोवर्तिभ्यः बालेभ्यः मुखनासिकावरकस्य च प्रयोगं न विधातुमस्ति परामृष्टम्। अन्ताराष्ट्रिय मुद्राकोषेण सूच्यौषधप्रयोगाभियानं यथाशक्यं यथाशीघ्रं च स्वदेशे प्रसारयितुं भारतमस्ति अभिनन्दितम्। एतस्य कोशविशेषस्य प्रवक्ता गैरी राइस इत्यसौ प्राख्यापयत् यत् सूच्यौषधप्रयोगाभियानस्य यथाशीघ्रं स्वदेशे प्रसारं सुलभायितुं महामारी विरुद्धं च सामाजिक सहकाररूपं व्ययं न्यूनायितुं भारतस्य घोषणा अस्ति न्यूनं प्रशंसार्हा। मुम्बईस्थे मलाड क्षेत्रे अतिवृष्ट्या भवनम् एकम् अभवत् ध्वस्तम्, यत्र 11 जनाः अभवन् कालकवलिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना मृतकानां कुटुम्बिजनैः सह स्वीय शोकभावः प्रकटितः। प्रधानमन्त्री राष्ट्रियापत् प्रतीकारकोषतः मृतकानां कुटुम्बेभ्यः 2 लाख रूप्यकाणि अथ 50,000 रूप्यकाणाम् अतिरिक्तं साहाय्यराशिं प्रदातुमस्ति उद्घुष्टम्। कांग्रेस दलीयः प्रमुखः युवा नेता जितिन प्रसादः भाजपा इत्यस्मिन् दले अभवत् सम्मिलितः। भाजपा इत्येतत् दलनेत्रा पीयूष गोयलेन जितिन प्रसादाय स्वदलीया सदस्यता स्वीकारिता। तावत् जितिनः वारद्वयं सांसदः अथ केन्द्र प्रशासने पूर्वं मन्त्रिपदम् अपि अस्ति निर्व्यूढवान्। विदेश व्यवहार मन्त्री एस जयशंकरः कुवैत देशस्य समकक्षेण सह साधितवान् वार्ताम्। इह संयुक्तायोगस्य यथाशीघ्रम् उपवेशनं भवेत् इत्येतेन निर्णयेन सह पारस्परिक प्रगतेः समीक्षामपि विधातुं सहमतिः प्रकाशिता। अग्रिमवर्षावसरीयं गणतन्त्रदिवसम् अभिलक्ष्य घोषयिष्यमाणेभ्यः पद्मपुरस्कारेभ्यः अध्यन्तर्जालम् अस्ति नामाङ्कनं जायमानम्। पद्मपुरस्कारेभ्यः नामाङ्कनं विधातुम् अन्तिमः दिनाङ्कः सेप्टेम्बर् मासस्य 15 दिनाङ्कः अस्ति। तावत् अध्यन्तर्जालीयं नामाङ्कनं तु padmaawards.gov.in इत्येतद् वेब फलकसङ्कुलमाध्यमेन एव सम्भवति इति विशेषः।
ब्रिटेन देशे G7 इत्यत्रत्यानां देशानां जायमानं शिखरसम्मेलन समायोजनम्। इह सम्मेलने कोरोना संक्रमणम् अवरोद्धुं पारस्परिकः विमर्शः जातः। एतेन सह एव स्वास्थ्यसेवा, ऋतुपरिवर्तनम् इत्यादि विषयेषु अपि चर्चा भूता। संयुक्तराज्यामेरिकीयेण राष्ट्रपतिना जो बाइडेन इत्यनेन जगतः सर्वतः निर्धनराष्ट्रेभ्यः 50 कोटि संख्यापरिमितं कोरोना प्रतिरोधकं फाइजर इत्याख्यं सूच्यौषधं दातुमस्ति समुद्घुष्टम्। G7 इत्येतस्य समूहस्य अन्ये सदस्यदेशाः अपि निर्धनराष्ट्रेभ्यः कोरोना रोधि सूच्यौषधस्य एकार्बुदसंख्यापरिमितम् अंशं प्रापयिष्यन्ति। प्रथितपूर्वस्य मुष्टिक्रीडकस्य डिंगो सिंहस्य अभवत् निधनम्। असौ यकृताधृतकर्करोगेण आसीत् प्रपीडितः। तेन 98-19-शततमाब्दे बैंकॉक नगर्याम् आयोजितायाम् एशिया महाद्वीपीय क्रीडा प्रतियोगितायां तावत् बैंटम वेट इत्यस्मिन् वर्गे स्वर्णपदकम् आसीत् देशाय विजितम्। श्रीलंका क्रिकेट दलविरुद्धाम् एकदिवसीयां 20-20 परां च श्रृंखलाम् उद्दिश्य भारतीयस्य क्रिकेट दलस्य जातं समुद्घोषणम्। शिखरधवनेन क्रीडायाः अस्याः संस्करणद्वये विधास्यते भारतीयदलनायकत्वम्। वैश्विकव्यवहाराणाम् अर्थगौरवख्यापिनीः प्रवाहे वार्ताः निशम्य सम्प्रति प्रवर्तामहे वयं संस्कृतरसधारा प्रसारणदिशि। मुकुल, संस्कृतरसधारा प्रसारणपरेषु प्रमुखप्रकल्पेषु परिगण्यन्ते संस्कृतपत्रिकाः। आम्, न केवलं भारते अपितु विश्वस्मिन्नपि विश्वे नैकेषां पाक्षिक, मासिक, त्रैमासिक, षाण्मासिक, वार्षिक पत्रपत्रिकादीनां प्रसारणं किं वा प्रकाशनम् अपि भवति। तेष्वेव पत्रेषु एकतमं गुजरातराज्यतः विश्वस्य वृत्तान्तः इत्याख्यं प्रकाश्यमानं पत्रं विद्यते। प्रकाशनमेतस्य जाति, धर्म, संप्रदाय भेदान् विनश्य ऐक्यभावं सुदृढीकरोति। प्रियदर्शकाः, तद्विषयकं च विवरणं प्रस्तूयते अत्र वृत्तेनानेन। गुजरातराज्यीय सूरतनगरं विश्वस्मिन् विश्वे स्वहीरकशाटिकोद्योगाय वर्तते सुख्यातम्। अत्रत्य हाटकेषु विक्रीयमाणाः शाटिकादयस्तु अत एव माणिक्याभादिभिर्भवन्त्येव प्रकाशिताः अपि। एतस्य नगरस्य एकान्या माणिक्यवज्रमणिरपि विकिरति स्वभाषाभासम्। असौ वर्तते भाः संस्कृतभाषायाः। एतस्याः एव भाषायाः दैनिकं वार्तापत्रं विद्यते विश्वस्य वृत्तान्तः इत्याख्यः। एतत् पत्रजनकौ स्तः श्रीमान् मुर्तज़ाः, श्रीमान् SN सञ्जीलिवालाश्च, उभावेव दाऊदी बोहरा मुस्लिम समाज सम्बद्धौ। पत्रमिदं सततप्रकाशनरूप संस्कृतप्रकाशप्रसारणपूर्वकं सम्पूरितवत् साम्प्रतं 10 वर्षाण्यपि। समाजस्य हितं संस्कृते निहितम् इति मतेन विश्वस्य वृत्तान्तः संस्कृतसमाचारपत्रस्य प्रकाशनम् आरब्धा। अद्य सम्पूर्णभारते अस्या पाठकाः नियमितरूपेण विश्वस्य वृत्तान्तः समाचारपत्र पठन्ति। बाल्यकालादेव संस्कृतप्रियः मुर्तज़ाः संस्कृतभाषायां टङ्कणप्रवीणत्वमस्ति भजमानः। सहैवानेन असौ संस्कृतभाषा सम्भाषणाय अपि प्रभवत्येव। संस्कृतभाषा भारतस्य अति प्राचीना सांस्कृतिकी भाषा मन्यते। संस्कृतभाषा भारतस्य राष्ट्रीयताया प्रतीकम्। अतः सर्वे भारतीयानां कृते संस्कृतस्य ज्ञानम् आवश्यकम्। समाचारपत्र सम्पादकः शिवराज झा महोदयः समर्पणपुरस्सरं सम्पादनकार्यं कुर्वन् नित्यमेव नव्यप्रयोगान् विदधाति, यस्मिन् दैशिकवैदेशिकवृत्तान्यतिरिच्य क्रीडाचलच्चित्रस्तम्भादयोऽपि विराजन्त एव। संस्कृतं न केवलं सर्वासु भाषासु जननी, परं भारतीय संस्कृति सभ्यता परंपराया द्योतकम्। विश्ववाङ्मयस्य पथिप्रदर्शकं
जीवन दर्शनस्य दर्शकम् आचारशास्त्रस्य शिक्षकं पुरुषार्थस्य प्रेरकं यतः समाजस्य हितं संस्कृते निहितम् इति उद्देश्येन न केवलं भारतवर्षे अपितु अखिलविश्वे गीर्वाणवाणी संस्कृतस्य सम्यक् प्रचारार्थं वयं विश्वस्य वृत्तान्तः दैनिक संस्कृत समाचारपत्रस्य प्रकाशनं कुर्मः। प्रायो विगत 5 वर्षैरेतस्यान्तर्जालीय संस्करणमपि वर्तते प्रकाश्यमानम्। अधुना चैतद्दूरभाषानुप्रयोगेऽपि वर्तते समुपलब्धम्, यतो दैशिकैर्वैदेशिकैश्च सर्वैः संस्कृतेन सहैव यथाकालं तन्त्रेणापि युज्यते। तेनैव च सह सर्वे संस्कृतभाषाज्ञाना लोकेनापि लोके प्रकाशन्ते। सत्यमुक्तं यत् ज्ञानं न कथमपि धर्मबन्धैरस्ति प्रतिबद्धमिति। पश्यतु, एतत् दैनिकपत्रमाध्यमेनापि सम्पृक्ता अस्ति अस्माकीना दिग्दिगन्तव्यापिनी सनातनी संस्कृतभाषा। नूनम् इदमेव संस्कृतमहत्त्वं सर्वत्र प्रचारयितुं संस्कृतसंवर्धने च कृतश्रमोऽस्ति अद्यतनः अस्मदीयः संवादातिथिः भारतविद्याविद् संस्कृतविद्वान् संस्कृतं विशेषतः प्रसारयन्तं पुदुचेरीस्थस्य श्री अरविन्द भारतीय संस्कृत संस्थान इत्यस्य निदेशकम् अत्र भवन्तं श्रीमत् सम्पदानन्दमिश्रवर्यम् अहं वार्तावल्यां कार्यक्रमे अभिनन्दामि। नमस्ते। श्रीमन्, मम आदिमः प्रश्नः अयं यत् नैकाभिः संस्थाभिः संयुक्तः भवान्, तस्मात् संस्कृतं संस्कृतिं च आधृत्य किं भूतं विशिष्टम् इदानीं समाचर्यते? आदौ अहं श्री अरविन्द भारतीय संस्कृति संस्थानस्य निदेशकरूपेण तत्र श्री अरविन्द सोसाइटी मध्ये कार्यरतः अस्मि। तत्र विविधप्रकल्पाः सञ्चाल्यन्ते अस्माभिः। विशिष्य श्री अरविन्दस्य श्रीमातुः या इच्छा आसीत् संस्कृतं भारतस्य राष्ट्रभाषा भवेत्। अपरञ्च प्रत्येकं भारतीयशिशुः संस्कृतं जानीयात्, अवश्यं जानीयात्, अवश्यं वदेत् इति श्रीमातुः या इच्छा आसीत्, तामेव इच्छाम् आधारीकृत्य विविधप्रकल्पान् स्वीकृत्य वयं तत्र कार्यं कुर्मः। एकमस्ति तत्र भारतीयसंस्कृतिसंस्था। अपरञ्च 16अधिक-2000तमे वर्षे वन्दे मातरं ग्रन्थागारन्यासः अस्माभिः प्रतिष्ठापितः। तत्र अस्माकं मुख्यकार्यं भवति विविध ग्रन्थानां तत्र कम्प्यूटरीकरणं, डिजिटलैजेशन् आफ् मैन्युस्क्रिप्ट्स्। अपरञ्च 14अधिक-2000तमे वर्षे मया संस्कृतबालसाहित्यपरिषद् प्रतिष्ठापिता। तत्रापि मुख्यं कार्यं भवति बालसाहित्यनिर्माणं, बालसाहित्यप्रचारप्रसारः। एतद् मुख्यं कार्यं भवति बालसाहित्यपरिषदः। बालेषु वा संस्कृतस्य प्रसारः कथं स्यात् विशेषतरः इति विषयमादाय कीदृशी योजना इदानीं समाचर्यते भवता? बालसाहित्यपरिषदः मुख्यं कार्यं भवति उत्कृष्टबालसाहित्यनिर्माणं, बालसाहित्यसमीक्षकाणां निर्माणं, बालसाहित्यस्य प्रचारप्रसारः, पुनश्च बालसाहित्यकाराणाम् अपि निर्माणं। यतोहि बालसाहित्यकाराणां बहु अभावः वर्तते, उत्कृष्टसाहित्यस्य अपि अभावः वर्तते। साहित्यम् एतादृशं भवेत् यथा बालानां मनोनुगुणं भवेत्, बालानाम् आन्तरविकासे तत् साहित्यं सहायभूतं भवेत्, तेषां चरित्रनिर्माणे, राष्ट्रियभावना या जागरणे, संवर्धने तत् साहित्यं, तादृशम् उत्कृष्टं साहित्यं वयं साहित्यानां निर्माणं वयम् अवश्यं बालानां कृते कुर्मः। किमर्थं बालाः इति यदा बालानां वर्धनं भवति, तेषाम् आन्तर्विकासः भवति, तत्र संस्कृतं यतोहि वैज्ञानिकी भाषा वर्तते, विज्ञानसम्मता भाषा वर्तते, तत्र मौलिकचिन्तनशक्तेः संवर्धनं, पुनश्च कल्पनाशक्तेः वर्धनं, पुनश्च तेषाम् आन्तर्विकासे यथा
मननं भवति, स्मरणं भवति, स्मृतिशक्तेः अभिवर्धनं, एतादृश आन्तर्विकासे संस्कृतं महत् सहायभूतं। संस्कृतभाषायाः महत् वैशिष्ट्यं वर्तते अस्मिन् क्षेत्रे। एनिमेटेड् फिल्म्स् इति भवति, अनुप्राणितं चलचित्रम् अथवा कार्टून् इति चलचित्रं, तत्र सर्वत्र यदि सबटैटल्स् इति उपशीर्षकं संयुज्यते अस्माभिः, तदानीमपि भाषायाः विकासः स्यात्, संस्कृतभाषायाः विकासः स्यात् इति भवति अस्माकं काचित् तत्र योजना। यथा अस्माभिः अपि मन की बात इत्यस्मिन् कार्यक्रमे तदेव उपशीर्षकसम्बद्धत्वं संयोज्यते, तर्हि अनेन कीदृग्भूता सफलता आसाद्यते अस्माभिः अथवा आसादयितुं शक्यते? तत्र उपशीर्षकत्वेन अन्यभाषाम् आश्रित्य वयं कर्तुं शक्नुमः। तदपि ये अन्यभाषा सम्बन्धिजनाः सन्ति ते अपि तत् पठित्वा संस्कृते किम् उच्यते, किं तत्र प्रचलति इति बोद्धुं शक्यन्ते। अपरञ्च ये श्रोतुं न शक्नुवन्ति, केवलं दृष्ट्वा एव शिक्षणं किं चलति तत्र दृष्ट्वा एव ज्ञातुं शक्यन्ते, तेषां कृते संस्कृते अपि यत्किमपि प्रचलति तत् संस्कृते अपि लेखनं प्रचलति चेत् उभयथा अस्माभिः कार्यं सम्पादयितव्यं, तेन महान् लाभः। अस्माभिः अपि श्रीगणेश इति बहु दीर्घं चलचित्रं तत्र डबिङ्ग् कृतं। कथावस्तु किं वर्तते? कथावस्तु च श्रीगणेशस्य जन्म वृत्तान्तम् अधिकृत्य एव, तारकासुरस्य वधः इति वृत्तान्तम् अधिकृत्य एव सम्पूर्णं चलचित्रं प्रायः होराद्वय अवधि। भवता जगन्नाथयात्रावसरे साक्षात् विवरणं प्रस्तुतं, तर्हि ईदृशाः एव प्रकल्पाः यदि क्रिकेट्, हाकी, फुट्बाल् इत्यादि स्पर्धासु अपि जीवत्प्रसारणं संस्कृतेन शक्यं, तर्हि एतदर्थं किं किम् आचरणीयं? यादृशाः शब्दाः अपेक्षन्ते, तत्र टेक्निकल् टर्म्स् वर्तते, तादृशानां शब्दानां निर्माणं बाहुल्येन अस्माभिः पूर्वं कृत्वा तदेव महत् कार्यं। शब्दाः सन्ति चेत् तर्हि कार्यं सुकरं। तत्रापि वैविध्यं भवति। तथा वैविध्यं भवति, तथापि तद्दृष्ट्या यदि तत्र शब्दानां निर्माणं भवति तेन जीवत्प्रसारणे तत् सुकरं भवति इति मम मतं वर्तते। तर्हि भिन्नभिन्नक्रीडाः अधिकृत्य नवनवशब्दानां निर्माणम् अवश्यं करणीयं। दिव्यवाणी एका वर्तते, आकाशवाणी इति, आकाशवाण्याः एकः प्रभागविशेषः इति, तत्रत्यः संस्थापकः भवान्। तत्र संस्कृतस्य वैविध्यं यत् सर्वं वर्तते तदाधृत्य किं किम् आचरितुं शक्यते इति वर्तते भवतः पार्श्वे इदानीं योजनाफलकं किमपि विशिष्टं? 2013 वर्षे दिव्यवाणी इति प्रसारणव्यवस्था मया आरब्धा प्रथमवारं। प्रायः एकलः एव सञ्चालयामि तत् रेडियो। तस्मात् प्रायः प्रतिमासम् अहं नूतनविषयान् तत्र स्थापयामि, उपरि करोमि। एकवारं तत्र उपरि करोमि चेत् एकमासं यावत् तदेव प्रचलति। 12 होरात्मकः कार्यक्रमः तत्र कार्यक्रमं तत्र संस्थाप्य तत्र वारद्वयं तस्य पुनरावृत्तिर्भवति। आम्, तत्र वैविध्यमपि वर्तते, यथा बालानां कृते गीतानि, बालानां कृते कथाः, युवकानां कृते कथाः, प्रौढानां कृते अपि तत्र कोऽपि संस्कृतम् अधिकृत्य, भारतम् अधिकृत्य, कमपि विषयम् अधिकृत्य यदि भाषणं प्रददाति तत्रापि प्रसारणं, तस्यापि तत्र उपस्थापनम्। एतत् कस्मिन् समये कः किं शृणोति तदपि भवितुम् अर्हति। तदर्थम् एकमासं यावत् समान एव कार्यक्रमः प्रचलति। एकस्मिन् मासे पुनः अहं 12 होरात्मकः कार्यक्रमः तत्र निर्माप्य पुनः विशेषसामग्री, पुनः नूतनसामग्रीं निर्माप्य पुनः तत्र उपरि करोमि। इदानीं प्रायः 60,100 देशेषु लक्षाधिकजनाः प्रतिदिनम् एतत् शृण्वन्ति। तेन संस्कृतं जीवद्भाषारूपेण जनानां कर्णगह्वरेषु पतितं भवति। संस्कृतं प्रति भवता नवा दृष्टिः इदानीं सम्प्रसारिता वर्तते, तदर्थम् अहं भवत्कृते समर्पयामि धन्यवादान्। धन्यवादः। प्रेरणास्पदं तु प्रेरणास्रोतः चलचित्रजगत् अपि कथञ्चित् तज्जगतः सुविख्यातो अभिनेता पद्मश्री पुरस्कारेण च सभाजितः इरफान खानः अकस्मात् स्मर्यते मया। असौ तु स्वीयाद्भूताभिनय कौशलेन
जनमनस्सु सर्वथैव राजश्यते। आम्, अचिरमेव दिवं प्रयाताय लोकस्मृतिषु परम् अमरत्वं गताय भावप्रबोधनकुशलाय तस्मै नैसर्गिकाभिनेत्रे प्रदीयते श्रद्धा सुमनाञ्जलिः अस्मदीये नहि त्वं माम् इत्याख्ये उपप्रभागे। हेलो भाइयों बहनों, नमस्कार। मैं इरफान। मैं आज आपके साथ हूँ भी और नहीं भी। हिंदी चलचित्र जगति यदापि समारभेत वार्ता नैसर्गिकाभिनयस्य तदा त्वनायासमेव स्मरिष्यते इरफान खान नामा अद्वितीय प्रतिभासम्पन्नोऽभिनेता स्वयं प्रथितशिखर सम्प्राप्त पुरुषः। स्वीयाभिनयक्षमत्वं समक्षं प्रस्तोतुं विनायासमेव सिद्धः प्रसिद्धश्चाभिनेता इरफानस्तु एकैकस्यापि चलच्चित्रस्य चरित्रं समुच्चस्तरं संस्पर्शयति स्म। मैं इंद्रजीत सिंह। हमारी तो गाली पर भी ताली पड़ती है और हमें आज भी राजा भैया बुलाया जाता है। रिश्तों में भरोसा और मोबाइल पर नेटवर्क ना हो तो लोग गेम खेलने लगते हैं। तुम कौन सा गेम खेल रहे हो? मेरा यकीन कीजिए सर, टारगेट को बिल्कुल शक नहीं है। ये हमारे पास आखिरी मौका है, इसके बाद हमको मौका नहीं मिलेगा। मेरा ख्वाब है कि उसको जिंदा इस पुल से खींच के लेके जाऊं और हिंदुस्तान के हवाले करूं। स्वजीवनारंभे असौ न कदापि अभिनयार्थमिष्टवान्, परं यथा समयं तदीय चयनं जातम् अन्ततः राष्ट्रीये नाट्यविद्यालये अभिनयक्षेत्रम् उद्घाटितम् अभवत्। तत्समक्षम् एवम् अभिनयारम्भे विहितं प्रशस्यम् अभिनयकार्यं तेन दूरदर्शने श्रीकांत, भारते खोज, चाणक्य, चंद्रकांता इत्येतादृशेषु प्रसिद्ध धारावाहिक कार्यक्रमेषु। अमात्य राक्षस, हमारे मन में आता है यदि हम साम्राज्ञी सुवासिनी से विवाह कर लेते हैं तो मगध के सिंहासन पर हमारा अधिकार माना जाएगा। ततोऽसौ सम्प्राप्त प्रवेशो भवत् बॉलीवुड इत्यपरपर्याय भूते व्यापके हिंदी चलचित्र संसारे। पूज्य माताजी, सादर चरण स्पर्श। सलाम बॉम्बे इत्यभिधानात्मकात् विगत शताब्दीकात् अष्टनवतितमाब्दीकात् चलचित्रात्। बाहर एक नमूना बैठा है, उस अंदर भेज दो। ततः प्रभृति तु विविध चलचित्रेषु तेनाभिनीतं चरित्र वैविध्यमेव। मैंने दिल से कहा ढूंढ लाना खुशी, ना समझ लाया गम तो ये गम ही सही। तदीयाभिज्ञानं तु सविशेषमभवत् परं मकबूल हासिल इत्येतत् चलचित्रद्वयेनैव। गुंडे हैं, सरकारी गुंडे हैं, हम क्रांतिकारी हैं। तुम लोग गुरिल्ला हो। अबे तुम लोग गुरिल्ला हो, गुरिल्ला वार किया जाएगा। गुरिल्ला उरिल्ला पढ़े हो कि ना पढ़े हो? इतः पश्चात् आगतं प्रसिद्धं स्लमडॉग मिलियोनियर इत्याख्यं चलच्चित्रम्। ततः पान सिंह तोमर इत्येतत् चलचित्रं तु सिद्धमभवत् चलचित्र जगति तदीयाभिनयाङ्कितमेव। हमारो नाम है सूबेदार पान सिंह तोमर। रेडियो में तुम्हारा नाम छा गया है। बंद करो जनपा, बंद करो। सारा देश के लिए दौड़ा, किसी ने ना पूछो। बागी बन गए तो सभी नाम जप रहे सारे। अत्रत्य प्रशस्याभिनयकारणात् तदीयात् आप्तवत् चलचित्रमेतत् राष्ट्रियं पुरस्कारमपि। Inside I'm very emotional and outside I'm very happy for my बिटिया तावी। बस अतरी अंग्रेजी आ गया हमें। हिंदी मीडियम इति शीर्षकान्विते चलचित्रे त्वसौ पश्चात् सम्मुखं समायातः चरित्रान्तरे एव। हास्यपुट प्रसारकम् अत्रत्यं चरित्रं तु तदीयम् आप्तवत् भृशं प्रशंसावचनं सर्वैरेव। भारत को अंग्रेजों से आजादी लेने में 200 साल लगे थे, तू 18 तक तो रुकी सकती है। प्रशस्याभिनय पथे स्वपद प्रसारकः इरफान खानस्त्वभवत् दौर्भाग्यात् परं वर्षद्वय पूर्वं कर्करोगेणैव आक्रान्तः। एतस्मात् कारणात् इंग्लिश मीडियम इति सिद्धमभवत् तदीयम् अन्तिममेव चलच्चित्रम्। वस्तुतस्तु बॉलीवुड चलचित्र जगत् समेत्य हॉलीवुड चलचित्र जगत्यपि सक्रियत्वं भजते स्म असौ इरफानः। तत्र तेन स्पाइडरमैन, जुरासिक वर्ल्ड, इन्फर्नो इत्येवं विधेषु बहुविध प्रसिद्धेषु चलचित्रेषु अभिनीय
आप्ता अक्षयैव वैश्विकी कीर्तिः। अबे मोहब्बत है इसलिए गाने दिया, जिद होती तो बाहों में होती। यद्यपि क्रूरेण करालकालेन असौ अद्वितीयोऽभिनेता अकालमेव अस्मत् एतल्लोकतश्च दूरीकृतः, परं चलच्चित्रप्रियस्तु प्रत्येकमपि दर्शकः सदैव स्मरिष्यति तम् अक्षिभ्यामेव संवादसम्पादनक्षमम् अक्षयकीर्त्यर्जकम् अभिनेतारम् इरफान खानम्। वयमपि समर्पयामस्तस्मै स्निग्धभावभरितम् इमं संस्मारणाञ्जलिम्। रजातौसिफविहितं नारायणदत्तस्वराङ्कितं च वार्तावलीवृत्तं डीडी न्यूज़। दरिया भी मैं, दरख्त भी मैं, जेहलम भी मैं, चनार भी मैं, दैर हूँ, हरम भी हूँ, शिया भी हूँ, सुन्नी भी हूँ। मैं हूँ पंडित, मैं था, मैं हूँ और मैं ही रहूंगा। नूनं स्वीय सहजाभिनय द्वारा सर्वेषां स्मृतिकुञ्जेषु चिराय राजिष्यते इरफान खानः। संगीत रस लीनेभ्यो दर्शकेभ्यः मुकुल अधुनैव पुनः स्मारणीयमस्ति आस्माकीनं साम्प्रतिकं स्पर्धागीतम्। दुनिया के रखवाले सुन दर्द भरे मेरे नाले, सुन दर्द भरे मेरे नाले। प्रिय प्रेक्षकाः, तावत् सत्वरं प्रेषयन्तु स्वीयानुवादान्। गीतानुवादैः सह भवद्भिः सर्वैः वार्तावलीविषयकाः स्वकीयानुभवाः अपि अवश्यमेव प्रेषणीयाः। वार्तावली माध्यमेन भवद्भिः सर्वैः सह संवादक्रमे कालः कथं याति समाप्तिम् इति नैव जानीमः। अधुना तु समापन्ना अस्ति अत्र अस्मदीया प्रस्थानवेला। पुनरेकदा च आनिष्यामः नवता नटिताम् आनन्दिनीं वार्तावलीं। भवतां समेषां वार्तावल्यै प्रदर्शितः स्नेहराशिः परमेतन्मध्ये वर्षतु अविरलमेव। तावत् पर्यन्तं सर्वेपि रमन्तां जीवनानन्दे। नमो नमः। ब्रह्म मुरारि सुरार्चितलिङ्गं निर्मल भासित शोभितलिङ्गम् जन्मज दुःख विनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनि प्रवरार्चितलिङ्गं कामदां करुणाकरलिङ्गम् रावण दर्प विनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सर्वसुगन्धि सुलेपितलिङ्गं बुद्धिविवर्धन कारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्।